वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परम लघु मंजूषायां स्फोटात्मक शब्द ब्रह्म स्वरूपं ध्वनि निरूपणं च इति एतदधिकृत्य अध्यापयिष्यामि। अयम् अष्टमः पाठः भवति भवतां। तत्र मुख्यांशाः प्रतिपाद्यमानाः ये वर्तन्ते ते इत्थं सन्ति। शब्द ब्रह्म स्वरूपं, ध्वनेर्द्वैविध्यं, प्राकृत ध्वनिः, वैकृत ध्वनिः, स्फोटस्य वाचकत्व क्रमः इति। एवञ्च यथोक्तम् अद्यतने पाठे स्फोटात्मक शब्द ब्रह्म स्वरूपं ध्वनि निरूपणं च मुख्यः अस्माकं विषयः भवति। मुख्यः विषयः तत्र ध्वनि स्वरूपं तस्य प्राकृत वैकृत भेदेन द्वैविध्यं, तत्रापि प्राकृतस्य स्फोट व्यञ्जकत्वं, स्फोटस्य वाचकत्व क्रमः, ततः वाक्यस्फोटस्य एव वाचकत्वं, स एव वृत्त्याश्रयः लोके ततः एव अर्थबोधः इत्येते अंशाः विस्तरेण अस्माभिः प्रतिपाद्यन्ते। एतत् सर्वं यन्निरूपयामि ततः प्राक्तनं किञ्चित् स्मारयामि। तेन पूर्वापर्य संबंधेन विषयावगाहनं भवतां सम्यक् भवेत्। तत्रादौ गते पाठे प्रतिपादितमासीत् यत् मीमांसकाः शब्दनित्यतावादिनोऽपि स्फोटं नाङ्गीचक्रुः। ते हि प्रत्येकं वर्णानां वाचकत्वम् अभिप्रयन्ति। एवमेव नैयायिकास्तु शब्दः कार्यः इत्येव वदन्ति। तेषां मते तु पूर्व उच्चरित वर्णेन अव्यवहितोत्तरत्व संबंधेन पश्चात् उच्चरित वर्णे संस्कारो जन्यते, तेन पदप्रत्यक्षता यद्वा शब्दन्यायेन चरमवर्ण पर्यन्तं जायमान वर्णैः पदप्रत्यक्षता अथवा पूर्व वर्णानुभवजन्य संस्कार सहचर चरमवर्णानुभवेन सा इत्येते अंशाः विस्तरेण तत्र निरूपिताः। तेषां निराकरणं च कृतम् अनुपपत्ति प्रदर्शन पूर्वकम्। ततः शब्द ब्रह्म रूपः स्फोटात्मकः शब्दः वृत्त्याश्रयो भवति इत्यपि तत्र निरूपितम्। अयं स्फोटात्मकः नित्यः शब्द ब्रह्म रूपः वृत्त्याश्रय शब्दः यदुच्यते परापश्यन्ति मध्यमा वैखरी इति चतुर्विद्वाक्सु सूक्ष्मतर मध्यमानादेन व्यङ्ग्यो भवति। तत्र चतुर्विद्वाग स्वरूपं वाक्स्वरूपं तु इत्थं तत्र वर्णितमासीत्। तथा हि परा वाङ्मूलचक्रस्था पश्यन्ति नाभिसंस्थिता हृदिस्था मध्यमा ज्ञेया वैखरी कंठदेशगा वैखर्या हि कृतः नादः परश्रवणगोचरः मध्यमया कृतो नादः स्फोटव्यञ्जक उच्यते इति। एतासु मध्यमा हि मूलाधारस्थेन पवनेन नाभिप्रदेशमाहत्य ततः हृदयदेशपर्यन्तमागतः वायुः। तेन वायुनाभिव्यक्तः नादः स्फोटव्यञ्जकः इत्यभिधीयते। वैखर्या तु तस्य परश्रवणगोचरत्वं सम्पाद्यते। एतादृश मध्यमानाद व्यङ्ग्यः शब्दः स्फोटात्मकः ब्रह्मरूपः नित्यश्च। एवञ्च यो नित्यः शब्द ब्रह्मरूपः स्फोटात्मकः शब्दः वृत्त्याश्रयः कथ्यते तत्स्वरूपं किमिति विस्तरेण अधुना पठामः वयं। तत्र स्फोटात्मकस्य शब्द ब्रह्मणः स्वरूपम् एवम् उक्तमस्ति। यथा वाक्यपदीये आरंभे भर्तृहरिणा कथ्यते अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इयं प्रथमा कारिका भवति। सर्वमपि जगत् ब्रह्मणः विवर्तरूपं मायोपहित चैतन्यं नाम ब्रह्म जगद्रूपेण विवर्तते अभिव्यज्यते इत्यर्थः। तद्वत् शब्द ब्रह्म अपि घटपटादि रूपेण अभिव्यक्तं भवति। एतदेव हि कारिकया स्पष्टीचकार वाक्यपदीयकारः। अनादिनिधनं नाम उत्पत्ति विनाशरहितं प्रागभावध्वंसयोः अप्रतियोगी कालपरिच्छेदातीतम् अवयव विभाग शून्यं नित्यमित्यर्थः। अक्षरं नाम व्यापकं क्षरणहीनं वा अन्योन्याभाव अत्यन्ताभावयोः अप्रतियोगी वस्तुदेश परिच्छेदातीतम् अश्नोतेर्वा सरोक्षरम् इति भाष्य व्युत्पत्तेः। यद्वा
अक्षराणि नाम वर्णाः अकार ककारादयः तेषाम् अभिव्यक्तेः निमित्तम् अक्षरम् बुद्धिस्थं प्रत्यक् चैतन्य अभिन्नं ब्रह्म इति प्रोच्यमानं यस्य बहिः परबोधनार्था बुद्धिः वृत्तेः अनुग्रहेण स्थानकरणेभ्यो विवृत्ता स्थूलवर्ण संघात रूपा अभिव्यक्तिर्निष्पद्यते यतः यस्मात् नाम उपादान कारणात् यतो वा इमानि भूतानि जायन्ते इत्यादि श्रुतिः वदति। तत्र इति श्रुतिनिर्दिष्टात् ब्रह्मणः जगतः कार्यमात्रस्य प्रक्रिया जन्मस्थिति विनाश रूपावस्था भेदः अर्थभावेन घटपटादि तत्तद्वाच्यार्थ स्वभावतया विवर्तते। नाम शुक्तिः रजतवत् स्वप्न विषयवद्वा मिथ्याभिन्न रूपोपग्रहणेन लक्ष्यते तद्ब्रह्म अविभक्त स्वरूपं वाच्यार्थ भेद कल्पना मूलं शब्दतत्वं शब्दात्मकं शब्दाभिन्नम् इति यावत्। अत्रेदं बोध्यम् उत्पत्तिर्द्विधा भवति परिणामो विवर्तश्च तत्र तात्विको अन्यथा भावः आद्यः यथा दुग्धस्य दधि परिणामः अयथार्थान्यथा भावः द्वितीयः यथा रज्ज्वा विवर्तः सर्पः शुक्तेश्च रजतम्। अत्र हि भ्रमवशाद् अंधकारादिकारणाद्वा रज्ज्वां यथा असत्य प्रतीतिः सर्पादीनां तद्वत् व्याकरणेऽपि पारमार्थिक नित्य शब्दस्य स्फोटात्मकस्य येन अर्थप्रतीतिर्भवति प्रकृति प्रत्ययात्मिका अपारमार्थिकी प्रतीतिः सा कल्पिता। अनया रीत्या शब्द ब्रह्मणः स्वरूपं वाक्यपदीये कथमुक्तमिति ग्रन्थकारेण विविच्य प्रस्तुतमस्ति। इतः परं स्फोटे भेद प्रतीतिः कथम् इति विषयम् आलोचयामः। तत्र अयं प्रश्नः भवति वाचकत्वेन अभिमतं स्फोटरूपं शब्दात्मकं ब्रह्म एकं विभु नित्यमिति उच्यते तर्हि पूर्वोक्ताः अष्टौ भेदाः तस्य कथमुपपद्येरन् किंच तस्य भेदस्वीकारे एकत्वोक्तेः अपि असंगतिः। अत्र समाधानमिदमस्ति स च स्फोटः यद्यपि एकः अखण्डश्च तथापि पदं वाक्यमिति व्यवह्रियमाणः जपाकुसुमादि लोहित्य पीतत्वादि व्यञ्जकोपरागवशाल् लोहितः पीतः स्फटिकः इति भानवत् वर्णादिव्यङ्ग्यः वर्णरूपः पदरूपो वाक्यरूपश्च विधीयते। यथा च मुखे मणिकृपाण दर्पण व्यञ्जकोपाधिवशात् दीर्घ्यवर्तुलत्वादिभानं तद्वत् अयं भावः। सः मध्यमानाद व्यङ्ग्यः स्फोटः एकः अखण्डश्च वर्तते। अत्र अयं भावः सः मध्यमानाद व्यङ्ग्यः स्फोटः एकः अखण्डश्च वर्तते तथापि अभिव्यञ्जकोपाधिवशात् पदरूपो वाक्यरूप इत्येव अष्टविधो भासते। व्यञ्जकरूप प्रतिबिम्बनात् तद्रूपरूषितैव स्फोटाभिव्यक्तिः इत्येकोऽपि नानात्वम् इव आपन्नः प्रतीयते। अयं भेदः न वास्तवः इति तदर्थः। तदेव दृष्टान्तेन स्पष्टयत् ग्रन्थकारः यथा स्फटिकमणिः अत्यंत स्वच्छो रक्तादिवर्णरहितः एव भवति किन्तु यदा जपाकुसुमादीनां सन्निधानं भवति तदा रक्तादिवर्णानां प्रतीतिर्जायते। इयं हि प्रतीतिः औपाधिकी व्यञ्जकगतैव न तु स्वाभाविकी। यथा वा मुखं स्वरूपे तिष्ठदपि मणिकृपाणदर्पणादि व्यञ्जकानां संपर्कात् तत्तद्वर्तुलाद्याकारं लभते अत्रापि मुखमेकमेव तथापि तत्तद्व्यञ्जकोपाधिवशात् तत्तदाकारतया भासते। न तावता मुखस्य नानात्वं हि भवति। इयमपि भिन्नाकार प्रतीतिः व्यञ्जकगतो उपाधिकी न तु वास्तविकी। एताभ्यां दृष्टान्ताभ्यां स्पष्टं यत् एक एव स्फोटः वर्णपद वाक्याभिव्यञ्जकोपादिभिः नानारूपेण प्रतीयते। तेन न तस्य एकत्वोक्तेः हानिः। तदेव अभिप्रेत्य भर्तृहरि अपि आह पदेन वर्णा विद्यन्ते वर्णेष्ववयवा न च वाक्यात् पदानामत्यन्तं प्रविवेको न कश्चन। तत्र अयमर्थः भवति पदे नाम वर्णसङ्घातत्वेन स्मृते पदे वर्णाः नाम कक्षगादयः न विद्यन्ते वर्णेष्वपि अवयवाः क अ इत्यादि रीत्या भागाः न सन्ति। एवमेव
वाक्यात् नाम पदसमूहः वाक्यम् अर्थसमाप्तौ इति परिभाषितात् वाक्यात् पदानां तदवयवत्वेन अभिमतानां सुप्तिङन्तानां कोऽपि प्रविपेकः प्रविभागः पार्थक्यं वा नास्ति इति। एवञ्च अखण्डवाक्यस्फोट एव मुख्यः एकः तस्यैव वर्ण पदरूपोऽयं सर्वोऽपि विभागः काल्पनिकः इति स्पष्टम्। अधुना अनया रीत्या अयं सर्वोऽपि विभागः स्फोटे भेदप्रतीतिः कथमिति प्रतिपाद्य स्फोटे व्यञ्जकधर्मावभासः कथं भवति इत्येतन् निरूपणं क्रियते। अत्र आदौ एवं प्रश्नः भवति, यदि स्फोटः अखण्डः तर्हि कथं कत्वादि व्यञ्जकधर्माः स्फोटे अवभासन्ते इति चेत् अत्र उत्तरं वस्तुतः अखण्ड एव स्फोटः नास्ति, तत्र कत्वं गत्वं वा। तत्र यद्यदवभासते तद्व्यञ्जकधर्मस्य अवभासमात्रं, स्फोटे अवभासमानं कत्वादिकं व्यञ्जकध्वनिनिष्ठमेव न तु स्फोटनिष्ठं तस्य ऐकत्वात्। न हि उपाधिकृतः मणिकृपाणादौ दृश्यमानः वर्तुलत्वादि धर्मः तन्मुखस्य भवति, तद्धि अवभासमात्रम्। वर्तुलत्वादि धर्मस्तु व्यञ्जके एव भवति न तु व्यङ्ग्ये मुखे। तद्वत् व्यञ्जक ध्वनिगत एव धर्मः कत्वगत्वादि वर्णैः अवभासते। स्फोटो हि व्यङ्ग्यो वर्णादि तद्व्यञ्जकः, व्यञ्जकधर्मो व्यङ्ग्ये प्रतिभासते एव, तेन व्यञ्जकध्वनिगत कत्वगत्वादिनां स्फोटे तद्व्यङ्ग्यत्वेन अवभासनं युक्तमेव। यथा हि एकः एव आकाशः उपाधिभेदेन तत्तद्धर्मयुक्तः भिन्नत्वेन अवभासते, घटाकाशो महाकाश इत्यादौ यथा वा एकत्वस्यैव चैतन्यस्य शरीरब्रह्माण्डाद्युपाधिवशात् तत्तद्धर्मविशिष्टस्य जीवेश्वर भेदो यथा वा एकत्वेपि जीवस्य शरीरमाश्रित्य भेदः तथैव एकोप्यखण्डः स्फोटः उपाधिवशात् कत्वाद्यनेकरूपेण विभक्त इव प्रतिभाति। एवञ्च औपाधिको भेदः इत्यत्र उपाधिः घटकत्वादिभिन्नः नाम घटाकाशदृष्ट्या घटः करूपस्फोटदृष्ट्या कत्वमित्याद्यर्थः, उपधेयस्तु आकाशस्फोटादिरेक एक एव इति तात्पर्यम्। अत्र पुनः प्रश्नः क्रियते, पूर्वोक्तं स्फोटस्य अखण्डत्वपक्षे संभवति, पदवाक्ययोः सखण्डत्वपक्षे स्थितानां मते कथं स्फोटस्य वाचकत्वम् एकत्वं स्यात् इत्युक्ते अत्र समाधानं, पदवाक्ययोः सखण्डत्वे तु अन्तिमवर्णव्यङ्ग्यस्फोटः एक एव। तावता पूर्वपूर्ववर्णानाम् आनर्थक्यं तु न तेषां तात्पर्यग्राहकत्वात्। न्यायनये चित्रगुरित्यादौ चित्रादिपदवत् अयं भावः। नैयायिका हि समासे व्यपेक्षावादम् आश्रयन्ति, ते हि शाब्दिकानामिव समासे विशिष्टां शक्तिं नाङ्गीकुर्वन्ति। तन्मते पृथक् पृथक् पदानां तत्रापि पृथक् पृथगेव अर्थः, लक्षणया अवयवभूतपदैरेव समस्तपदार्थः प्रकाश्यते इति तन्मतम्। यथा चित्रगुरिति पदे चित्रा गौः यस्य इति समानाधिकरण बहुव्रीहि समासः, तत्र चित्रगूपदादौ एकदेशान्वय स्वीकारे गोपदस्य गोस्वामिनि लक्षणा गविचित्राभेदान्वयः। यदि तत्र पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन इति न्यायेन एकदेश अन्वयः न स्वीक्रियते, तदा गोपदस्य चित्रगोस्वामिनि लक्षणा चित्रपदं तात्पर्यग्राहकम् इति स्वीकर्तव्यम्। तथैव व्यङ्ग्यत्वं चरमवर्णस्यैव तेनैव स्फोटो व्यज्यते। पूर्वपूर्ववर्णस्तु तात्पर्यग्राहक एव इति पदवाक्य सखण्डत्ववादिमतेपि स्फोटस्य एकत्वम् अव्याहतमेव। एवञ्च स्फोटे कथं तत्र व्यञ्जकधर्मावभासः भवति इत्यपि निरूपितम्। सम्प्रति ध्वनेः द्वैविध्यम् अधुना निरूप्यते। एवञ्च एतावता व्यञ्जकध्वनिगतं कत्वादिकं स्फोटे अवभासते इति प्रतिपाद्य तस्य भेदनिरूपणं सम्प्रति क्रियते। तथा हि ध्वनिः द्विविधः, प्राकृतः वैकृतश्च। तत्र प्रकृत्या नाम अर्थबोधनेच्छया स्वभावेन वा जातः स्फोटव्यञ्जकः प्रथमः प्राकृतः,
तस्मात् प्राकृतात् जातः विकृत विशिष्ट चिरस्थायी निवर्तकः वैकृतिकः द्वितीयः इति। यथा हरिणाप्युक्तं वाक्यपदीय ब्रह्मकाण्डे स्फोटस्य ग्रहणे हेतुः प्राकृतो ध्वनिरिष्यते शब्दस्योर्ध्वम् अभिव्यक्तेः वृत्तिभेदे तु वैकृताः ध्वनयः समुपोहन्ते स्फोटात्मा तैर्न भिद्यते इति। तत्र शब्दस्य अभिव्यक्तेः ऊर्ध्वं वैकृताध्वनयो जायन्ते इति शेषः। तत्र कारिकागत वृत्तिभेद इति पदं ग्रन्थकारः स्वयं व्याख्याति कारिकाम् अन्याम् उद्धृत्य, तथा हि अभ्यासार्थे द्रुतावृत्तिः मध्या वै चिन्तने स्मृता शिष्याणाम् उपदेशार्थं वृत्तिरिष्टा विलम्बिता इति। तिसृषु वृत्तिषु समुपोहन्ते कारणानि भवन्ति इत्यर्थः। स्फोटस्तु तैः न भिद्यते इति तदर्थः। अतः किं तत्त्वं किं रहस्यम् अस्याः कारिकायाः उद्धरणे इत्युक्ते प्राकृतः वैकृतश्च इति ध्वनिः द्विविधः इति यदुक्तं, तत्र प्राकृतध्वनिं विना स्फोटः सामान्यरूपेण विशेषरूपेण वा न भासते इति प्राकृतध्वनिव्यतिरेकेण स्फोटस्य कथमपि अभानात् प्राकृतध्वनिं स्फोटरूपमिव मन्यन्ते। प्राकृतध्वनिरेव च ह्रस्वदीर्घप्लुतादिभेद व्यवहार हेतुरिति प्राकृतध्वनिगत कालभेदस्य प्राकृतध्वन्यभिन्न अभिन्नत्वेन प्रतीते स्फोटे प्रतीतो बाधकाभावः। वैकृतध्वनिस्तु प्राकृतध्वनि प्रतीतं स्फोटं स एव अयम् इति रूपेण चिरकालम् उपलम्भयति। एवंच वैकृतध्वनिः स्फोटाभिव्यक्त्युत्तरं जायते इति तद्गत भेदाः स्फोटे नारोप्यन्ते इति तद्भेदेन न स्फोटभेदः। एवंच वैकृतध्वनिभिः स्फोटो न भिद्यते तमादाय च ध्वनिकृता वृद्धिरिति भाष्यम्। तत्र तपरसूत्रे भाष्ये एवं तर्हि स्फोटः शब्दः ध्वनि शब्दगुणः कथं यथा भैर्याहन्ता भैरिमाहत्य कश्चित् 20 पदानि गच्छति कश्चित् 30 कश्चित् 40 स्फोटस्तावानेव ध्वनिकृता वृद्धिः इत्युक्तम्। अत्र ध्वनिकृता नाम वैकृतध्वनिकृता वृद्धिः नाम उपलब्धिकालवृद्धिः न तु स्फोटवृद्धिः। उपलब्धिकालवृद्धिरेव भवति, स्फोटवृद्धिः नैव। एवञ्च वैकृतध्वनिस्तु केषाञ्चित् अल्पकालम् उपलब्धिजनकः केषाञ्चित् बहुकालम् उपलब्धिजनको लक्ष्यते। अनेन भाष्येण स्पष्टं यत् प्राकृतध्वनिना स्फोटस्य अभिव्यक्त्युत्तरमेव वैकृतध्वनिः उत्पद्यते। तत्र च वैकृतध्वनिना द्रुतमध्य विलम्बित वृत्तिभेदाः एव क्रियन्ते न तु स्फोटभेदाः इति। तत्र वृत्तिभेदस्तु इत्थं ग्रंथादीनाम अभ्यासार्थे पौनः पुण्येन अध्ययने द्रुता नाम शीघ्रोच्चारण अनुकूला वृत्तिः नाम व्यापारः भवति। यदा ग्रंथादीनाम अभ्यासः अस्माभिः क्रियते तदानीं स्वयं पठनवेलायां बहुवेगेन वयं पठामः। शीघ्रोच्चारणानुकूला वृत्तिः तत्र भवति। चिन्तने तु शब्दानुशीलने नाम मध्यावृत्ति नाम न द्रुता न विलम्बिता इति। यदा चिन्तनं क्रियते पठितस्य तदानीं तु एवम् आलोच्यमाने सति शनैः नाम बहु वेगेन अपि न भवति शनैरपि न भवति। एवञ्च अनन्तरं शिष्याणाम् उपदेशार्थम् अध्यापनार्थं च विलम्बितोच्चारणानुकूला वृत्तिः आश्रीयते। यथा भवतां कृते इदानीं पाठ्यते तदानीं निधानेन पदानि मया तत्र उच्यन्ते, अन्यथा वेगेन उच्यमाने सति भवतां बोधः न स्यात्। तदेव उच्यते अध्यापन काले द्रुताश्रयणे छात्राणां ज्ञानजनकत्वाभावः एवमेव मध्यमायामपि। अस्य प्रकृतस्य च अयं सम्बन्धः यत् एक एव स्फोटात्मकः शब्दः अध्ययनकाले चिन्तनकाले अध्यापनकाले च वर्तते। नाम ये शब्दाः मया अधीता त एव शब्दाः चिन्तनवेलायामपि आसन्, त एव शब्दाः भवताम् अध्यापनकाले अपि वर्तन्ते। एवञ्च एक एव स्फोटात्मकः शब्दः अध्ययनकाले चिन्तनकाले अध्यापनकाले च वर्तते। स च वैकृतध्वनिः भिन्न भिन्न स्थितौ वृत्तिभेदस्य कारणत्वं सम्पद्यते, न तावतापि तस्य स्फोटात्मकस्य शब्दस्य स्वरूपे भेदस्तु जायते इति कथनस्य अभिप्रायः। एवञ्च अत्र
अस्माभिः किं कृतं, यः शब्दः तस्मिन् समये नाम अध्यापनकालात् प्राक् अध्ययनकाले चिन्तनकाले च आसीत् स एव अधुना भवतां कृते अपि वर्तते इति स्फोटस्य भेदः नास्ति इति भवतां स्पष्टप्रतीतिः अधुना जाता स्यात्। अधुना स्फोटस्य वाचकत्वक्रमः अस्माभिः निरूप्यते। स्फोटविषये निरूपितम्। इतः परं वक्तृश्रोतृ मध्ये यदा वक्ता शब्दमुच्चारयति तदा बोद्धुः केन क्रमेण बोधो जायते, कथं तस्य बोधकत्वम् इति तस्य स्फोटस्य वाचकत्वरीतिं नाम अर्थबोधक्रमं वयं पश्यामः। अधुना यदा केनचित् वक्त्रा घटमानय इति वैखरी नादः प्रयुक्तः, एवं प्रयुक्तः सः केनचित् श्रोत्रेन्द्रियेण गृह्यते। सः नादः श्रोतुः बुद्धिहृद्गतः सन् नाम बुद्धिविषयः सन् हृत्प्रदेशं प्राप्तः। अर्थबोधकं शब्दं नाम मध्यमानाद व्यङ्ग्यं स्वनिष्ठकत्वादिना, अत्र स्वं नाम वैखरीनादः, तन्निष्ठं यत् कत्वादिकं तेन स्वनिष्ठकत्वादि वर्णधर्मेण नाम कत्वाद्यवच्छिन्नेन व्यञ्जयति। तस्मात् वैखरीनाद व्यक्तात् अर्थबोधः भवति। अस्मिन् पक्षे स्फुटति अर्थः अस्मादिति व्युत्पत्त्या स्फोटः नाम शब्दः। अयं श्रोत्रविषयकः क्रमः। इत्थं श्रोत्रविषयकः क्रमः उक्तः। सम्प्रति वक्तृविषयकः क्रमः उच्यते। उच्चारयितुस्तु नाम यथा अहम् उच्चारयन् अस्मि तद्वत् उच्चारयितुस्तु युगपदेव मध्यमा वैखरीभ्यां नादः नाम शब्दः उत्पद्यते। तत्र मध्यमा वैखरीनादयोः वैखरीकृतनादः वन्यादेः फूत्कारादिवत् मध्यमानादोत्साहकः। यथा अप्रज्वलिताग्निः फूत्कारोत्साहेन प्रज्वलितो भवति, तत्र फूत्कारः प्रेरको भवति, तथैव वैखरीनादः मध्यमानादस्य उत्साहकः इत्यर्थः। मध्यमानादः स्फोटं व्यञ्जयति इति शीघ्रमेव ततः अर्थबोधः। श्रोतुस्तु क्रमिकं ज्ञानमुत्पद्यते, अतः विलम्बेन बोधः इति अनुभवसिद्धोऽयं विषयः। अत एव बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलति आकाशदेशः शब्दः इत्याकरग्रन्थः संगच्छते। तत्र अयूण इति भाष्ये उक्तमेतत्। श्रोत्रोपलब्धिः नाम श्रोत्रे नाम श्रोत्रेन्द्रिये उपलब्धिः प्रापणं यस्य तादृशः निर्ग्राह्यः नाम निश्चयात्मिकया अंतःकरणवृत्त्या ग्रहणयोग्यः प्रयोगेण उच्चारणेन अभिज्वलितः अभिव्यक्तः आकाशदेश नाम आकाशस्थानीय कर्णशष्कुल्यवच्छिन्नं नभ एव श्रोत्रम् इति उच्यते। तत्र तद्देशः स्थानं यस्य शब्दस्य सः शब्दः इत्यर्थः। अत्र कत्वादिना श्रोत्रोपलब्धित्वं स्फोटात्मकपदादिरूपेण तु बुद्धि निर्ग्राह्यत्वं, स च प्रयोगेण वैखरी रूपेण अभिज्वलितः नाम स्वरूपरूषितः इत्युक्ते स्वरूपेण प्रकटीकृतः इत्यर्थः इति तद्भाष्यस्य अयम् आशयः वर्तते। एवं कत्वादिना वर्णरूपेण श्रोत्रोपलब्धिः स्फोटात्मकपदादिरूपेण बुद्धि निर्ग्राह्यत्वं तदा प्रत्येकं वर्णपदवाचकत्वम् आयातम्। तथा स्वीकारे गौरवं स्यात्। अतः ग्रन्थकारः कथयति तत्रापि नाम वर्णपदस्फोटादि स्वीकारेपि शक्यत्वस्य नाम शक्यजातेः इव शक्ततावच्छेदिकायाः वर्णपदवाक्यनिष्ठजातेः वाचकत्वम्। अयमाशयः अस्य नाम व्यक्तिः पदार्थः इति स्वीकारे आनन्त्य व्यभिचारादिदोषाणां सत्त्वात् यथा जातौ शक्यत्वं स्वीक्रियते, एवमेव अत्रापि वर्णपदवाक्येषु विद्यमानायाः शक्ततावच्छेदिकायाः जातेरेव वाचकत्वं स्वीकार्यं लाघवात्। तदुक्तं हरिणापि अनेक व्यक्त्यभिव्यङ्ग्या जातिः स्फोटः इति स्मृता इति वाक्यपदीये ब्रह्मकाण्डे इयं कारिका वर्तते। नाम अनेक व्यक्त्यभिव्यङ्ग्या नाम अनेकाभिः घटपटरूपाभिः व्यक्तिभिः अभिव्यक्ता घटत्वपटत्वरूपा जातिः स्फोटः इति स्मृता इत्यर्थः। एवञ्च यतः वर्णादीनां व्यञ्जकत्वं सिद्धं ततः अष्टविधस्फोटात्मकः शब्दः वृत्त्याश्रयः। वस्तुतस्तु वाक्यस्फोटः वाक्यजातिस्फोट एव वा वृत्त्याश्रयः, ततः एव लोके अर्थबोधादिति। अस्य अयमाशयः वर्णस्फोटः द्विविधः।
वर्णजातिस्फोटः वर्णव्यक्तिस्फोटश्च पदस्फोटोऽपि त्रिविधः पदजातिस्फोटः सखंड पदव्यक्तिस्फोटः अखंड पदव्यक्तिस्फोटश्च वाक्यस्फोटोऽपि त्रिविधः वाक्यजातिस्फोटः सखंड वाक्यव्यक्तिस्फोटः अखंड वाक्यव्यक्तिस्फोटश्च एषु उपर्युक्तेषु स्फोटभेदेषु वाक्यस्फोटः मुख्यः। कुतः अस्य सर्वापेक्षया प्राधान्यमिति चेत् लोके वाक्यस्फोटस्यैव अर्थबोधकत्वं तेनैव अर्थपरिसमाप्तिश्च मन्यते। यतः लोके न वर्णः नापि पदं निराकांक्षरूपेण ज्ञानं जनयितुं समर्थं। वाक्यं हि व्यवहारे शक्तिग्रह साधनम् इति तस्मात् निराकांक्षरूपेण ज्ञानं तु वाक्यादेव भवितुमर्हति। तदित्थम् उदाहरणेन स्पष्टं भविष्यति। तथा हि केनचित् यदि केवलं क ख इत्यादिकम् उच्चार्यते तर्हि केवलं ककारः खकारः अनेन प्रयुक्तः इति मात्रं बोधो भवति। ततः पुनः किमिति आकांक्षा तु नैव शाम्यति। एवमेव यदि गच्छति इति पदमात्र प्रयुक्ते सति कः गच्छति, कुत्र गच्छति, केन गच्छति, कं गच्छति एवं इत्याद्याः आकांक्षाः उत्पद्यन्ते। यदा तु रामः यानेन ग्रामं गच्छति इति पूर्णं वाक्यं प्रयुज्यते तदा तु अर्थस्य समाप्तेः नान्याकांक्षा उदेति। अनेन उदाहरणेन स्पष्टं जातं यल्लोके वाक्येनैव अर्थावबोधः अर्थस्य परिसमाप्तिश्च जायते। इत्येतावता ये विषयाः अस्माभिः अत्र निरूपिताः अस्मिन् पाठे तेषां सर्वेषामपि सारः अधुना कथ्यते। तेन भवतां दृढीकरणं भवति। तत्र अस्माभिः स्फोटात्मकस्य शब्दब्रह्मणः स्वरूपं ज्ञातं वाक्यपदीयोक्तदिशा आदौ। तद्धि अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः इति। तदनु ध्वनेः द्वैविध्यं प्रतिपादितं। तद्धि द्विविधो ध्वनिः प्राकृतो वैकृतश्च। प्रकृत्या अर्थबोधनेच्छया स्वभावेन वा जातः स्फोटव्यञ्जकः प्राकृतः। तस्मात् प्राकृतात् जातः विकृतिविशिष्टः चिरस्थायी निवर्तकः वैकृतिकः। तत्र स्फोटव्यञ्जकस्तावत् प्राकृतः भवति इत्यत्र हरिकारिका प्रमाणतया अस्माभिः उपन्यस्ता। वैकृतध्वनिः स्फोटाभिव्यक्त्युत्तरं जायते इति तद्गतभेदाः स्फोटे नारोप्यन्ते इति तद्भेदेन न स्फोटभेदः। वैकृतध्वनिना तु द्रुतमध्य विलम्बित वृत्तिभेदाः एव क्रियन्ते न तु स्फोटभेदाः इत्यर्थः। ततः स्फोटस्य वाचकत्वक्रमः उपपादितः। तत्र वक्त्रा घटमानय इति वैखरीनादे प्रयुक्ते सति श्रोत्रेन्द्रियेण सः नादः गृह्यते। सः नादः इन्द्रियद्वारा बुद्धि रद्गतः सन् अर्थबोधकं शब्दं स्वनिष्ठकत्वादिना व्यञ्जयति। तस्मादर्थबोधः। उच्चारयितुस्तु युगपदेव मध्यमा वैखरीभ्यां नादः उत्पद्यते। तत्र वैखरीनादो वह्न्यादेः फूत्कारादिवन् मध्यमानादोत्साहकः मध्यमानादः स्फोटं व्यञ्जयति। तस्य शीघ्रमेव ततः अर्थबोधः। श्रोतुस्तु विलम्बेन इति भेदः। इत्येतन्निरूप्य अन्ते जातिस्फोटस्यैव व्यङ्ग्यत्वं लाघवात्। तत्रापि वाक्यस्फोटः वाक्यजातिस्फोटो वा मुख्यः। तथा एव लोके अर्थबोधादित्येते सर्वेपि अंशाः विस्तरेण प्रतिपादिता भवद्भिः अधिगता इति मन्ये। एवं अनया रीत्या समाप्तः अयं पाठः। शुभम्।